ॐ सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः। सबै सबैमा जय श्री राधे। आज पनि हजुरहरूलाई मैले श्रीमद् भागवतको प्रथम स्कन्द अन्तर्गत 8औं अध्याय श्रवण गराउन गइरहेको छु। ध्यान दिएर श्रवण गर्नुहोला। ओम नमो भगवते वासुदेवाय। अथाष्टमोऽध्यायः। सूत उवाच अथ देशं परेतानां स्वानामुदकमिच्छतां दातुं सकृष्णा गंगायां पुरस्कृत्य ययुः स्त्रियः तेनीयोदकं सर्वे विलप्य च भृशं पुनः आप्लुता हरिपादाब्जरजः पूतसरिज्जले तत्रासीनं कुरुपतिं धृतराष्ट्रं सहानुजं गान्धारीं पुत्रशोकार्तां पृथां कृष्णां च माधवः सान्त्वयामास मुनिभिर्हतबन्धून् च चार्पितान् भूतेषु कालस्य गतिं दर्शयन्न प्रतिक्रियां साधयित्वा जातशत्रुः स्वं राज्यं कितवैर्हृतां घातयित्वा सतो राज्ञः कचस्पर्शच्छतायुषः याजयित्वा स्वमेधैस्तं त्रिभिरुत्तमकल्पकैः तद्यशः पावनं दिच्छु शतमन्युरिवातनोत् आमन्त्र्य पाण्डुपुत्रांश्च शनियोद्धवसंयुतः द्वैपायनादिभिर्विप्रैः पूजितैः प्रतिपूजितः गन्तुं कृतमतिर्ब्रह्मन् द्वारकां रथमास्थितः उपलेभे विधावन्तीमुत्तरां भयविह्वलाम् उत्तरोवाच पाहि पाहि महायोगिन् देवदेव जगत्पते नान्यं त्वदभयं पश्य यत्र मृत्युः परस्पराम् अभिद्रवति मामीश सरस्तप्तायसो विभो कामं दहतु मां नाथ मामे गर्भो निपात्यताम्। सूत उवाच उपधार्य वचस्तस्य भगवान् भक्तवत्सलः अपाण्डवमिदं कर्तुं द्रोणेरस्त्रमबुध्यत तर्हि वाथ मुनिश्रेष्ठ पाण्डवः पञ्चसायकान् आत्मनोऽभिमुखान् दीप्ता नालच्छास्त्राण्युपादतः व्यसनं वीक्ष्य तत्तेषामनन्यविषयात्मनां सुदर्शनेन स्वास्त्रेण स्वानां रक्ष्यां व्यदात् विभुः अन्तःस्थ सर्वभूतानामात्मा योगेश्वरो हरिः स्वमायया वृणोद्गर्भं वैराट्यः कुरुतन्तवे यद्यप्यस्त्रं ब्रह्मशिरस्त्वमोघं च प्रतिक्रियां वैष्णवं तेजासाद्य समसाम्यद्भृगद्वः मामं स्ताहि तदाश्चर्यं सर्वाश्चर्यमयेच्युते य इदं मायया दिव्य सृजत्यवति हन्त्यजः ब्रह्मतेजो विनिर्मुक्तैरात्मजैः सह कृष्णया प्रयाणाभिमुखं कृष्णमिदमाह वृथासते। कुन्त्युवाच नमस्ये पुरुषं त्वाद्यमीश्वरं प्रकृतिः परम् अलक्ष्यं सर्वभूतानामन्तर्बहिरवस्थितां मायाजवनिकाच्छन्नमज्ञाधोच्छजमव्ययं न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा।